वश्येमाक्षिभिर्यद्राः स्त्रिरङ्गे सुष्ठुवांसस्तनूभिर्व्यशेम देवहि तञ्जदायुः शतमिन्द्र शरदो अन्धि देवायतरा नः शक्राजरसं तनूनाम् पुतरासो यत पितरो वन्दिमानो मध्यारीरिषदायुर्गन्धो अदितिरद्यौरदितिरन्तरिक्षमदितिरमाता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदितिर्नर्वणाः स्वस्ति पूषा असूरो दधातु नः स्वस्ति द्यावा पृथिवी सूतेतुना स्वस्तये वायुमुपब्रवामहे सोमौ स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणौ स्वस्तये स्वस्तयो आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवा अवन्द्रुभवस्वस्तये स्वस्ति नो रुद्रः पात्वंहसः स्वस्ति मित्रा वरुणा स्वस्ति वच्चे रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदितिगुधि स्वस्ति बन्धा मनोजरेम सूर्या चन्द्रमसा विवा पुनरतदाघ्नताजानता सङ्गमीमहि स्वस्त्ययोऽनन्तार्क्षमरिष्टनेमिं महदभूतं वायसन्देवतानाम् असुरग्नमिन्द्रसकौ समत्सु बृहद्यशो नावमिवारुहेम औहोमुच मां गिरसङ्गयन् च स्वस्त्यात्रेयं मनसा च दार्क्ष्यम् प्रयातपाणिशरणं प्रपद्ये स्वस्ति संवादेष्वभयन्नोऽस्तु शन्न इन्द्राग्ने भवतामवोभिषन्न इन्द्रावरुणाराधौर्या शमिन्द्रा सोमा सुहिताय शय्यो शन्न इन्द्रा भूषणा वाजसातौ शन्नो भगः शमो नः शंसो अस्तु शन्नः पुरन्धिः शमो सन्दुरायाः शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पूर्वजातो अस्तु शन्नो धाता शमो धर्तारो अस्तु शन्नो उरुति भवतु स्वधाभिः शौरोदसी बृहती शन्नो अदरिशन्नो देवानां सुहवान् सन्तु शन्नो अग्निर्ज्योतिरनेकोऽस्तु शन्नो मित्रावरुणामश्विनाशाम् शन्नः सुकृताः सुकृतानि सन्तु शन्नो इशिरो अभिवातुवाताः शन्नो द्यावा पृथिवी पूर्वभूतौ शमन्तरिक्षन्दृशयेनोऽस्तु शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणस्तु शंसाः शन्नो रुद्रो रुद्रेभिर्जला शन्नस्त्वष्टानाभिर्यशृणोतु शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावा नः शमो सन्तु यज्ञाः शन्नः स्वरूणां मितयो भवन्तु शन्नः प्रस्वा शं वस्त्वेदीः शन्नः सूर्य उर्दक्षा उदेतु शन्नः सहस्रः प्रदिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः शमो सन्द्गावाः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्गाः शन्नो विष्णुः शमो पूषानो अस्तु शन्नो भवितनौषं अस्तु वायुः शन्नो देवः सविता त्रायमाणः शन्नो भवन्तु शतो विभाति
शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सह धीभिरस्तु शमविषातः शमूरातिशातः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः शन्नः सत्यस्य पतयो भवन्तु शन्नो अर्वन्तः शमु सन्तु गावाः शन्न अर्भवस्कृतस्वस्ताः शन्नो भवन्तु पितरो हवेषु शन्नो अज एकपाद्देवो अस्तु शन्नो हिर्बुद्ध्याशंसमुद्रः शन्नो अपानवातेरुरस्तु शन्नः पृष्टिर्भवतु देवगोपा आदित्या रुद्रावसवो दुषन्धेदं ब्रह्म क्रियमाणन्नवीयः शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उते यज्ञियासा ये देवानायज्ञियानां मनोर्यत्रा अमृतारुतज्ञाः तेनो रासन्दा मुर्गाय मध्ययूयं वा तस्वस्तिभिः सदा नः शम्भतीः पारयन्ते देहं रक्षन्ति वचो युजा अभ्यारन्तयमाके तुय्य एवेदमिति ब्रवन्न भासाके तुम वरिष्ठतं भारतीर्ब्रह्मवरधनीः सञ्जानानामहि माता य एवेदमिति ब्रवत इन्द्रस्तं किं विभुं प्रभुं भानुनेयं सरस्वती येन सूर्यमरो चेद्येने मे रोदसी उभे जुषस्वाग्ने अंगिरः काण्वं मेध्याधिं मात्वा सोमस्य परबृहत्सुतस्य मधुमत्तमः तमग्ने अंगिरश्चोदस्वदेववीकमः आशन्तमशन्तमाविरविष्टिविश्रान्ति स्वस्ति म कुर्वता शन्नः कनिकृतद्देवः पर्जन्यो अभिवर्षदो शन्नो द्यावा पृथ्वी शं प्रजाभ्यः शन्न एदिद्रिपदे शञ्चतुष्पदे यतो इन्द्रभयामहे ततो नो अभयं कृधि मघवञ्चक्तितवदन्न ऊतिभिर्विधिविशो विवृधो जहि त्वहिराधस्पदे राधसो महः श्रेयस्यासि विधतः तन्त्वा वयं मघवन्निन्द्रगिर्वणस्तुतावन्तो हवामहे इन्द्रस्परुतवृत्रः परस्पानो वरेण्यः स नो रक्षिषच्चरमो समध्यमो सपश्चात्पातु नः पुरः त्वन्नः पश्चादधरादुत्तरात् पुर इन्द्रनिपाहि विश्वताः आरे अस्मत्कृणु हि देव्य भयमारे हेतिर्देवीः अद्याद्याश्वश्व इन्द्रद्रा स्वपरे च नः विश्वातनो दरिद्रो सत्पते अहादिवानक्तञ्जरक्षसः प्रभङ्गीशूरो भगवाद्वीमः सम्मिश्लो वीर्यायकम् उभाते बाहुरुषणाशदक्रतो नियावज्रं निमीक्षतोः भद्रन्नो अपि वातयमनाः आशुष्यशानो वशवो न युग्मो घनाघनः क्षोभणश्चर्षणीनां सङ्क्रन्दनो निमिषे कविरशतौ सेना अजयत्साकमिन्द्राः सङ्क्रन्दनेना निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयतत्सहद्वयुधो नरयिषु अस्ते न वृष्णा स इषु हस्तैः सनिषङ्गविरवशि
संसृष्टा सुयुध इन्द्रो गणेन संसृष्टजित्सो बाबा शरद्यो कृतन्वा प्रतीताभिरस्ता बृहस्पति परिह्रियारथे नरक्षोहामितराम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधादयन् अस्माकमेध्यभितारथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहो जातयित्रमिन्द्ररथमादिष्ठ गोविद गोत्रभिदं गोविदं वज्रबाहुन्दयन् तमजमप्रमृणन्तमोजसा इमौ स जाता अनुवीरयध्वमिन्द्रौ सखायो अनुसौरभद्वाम् अभिगोत्राणि सहसागाः मानोदयो वीरशतमन्युरिन्द्राः दुश्चवनः प्रूतनाशालो युध्यो स्माकौ सेना अवतु प्रयुत्सु इन्द्रो आसान्नेता बृहस्पतिर्दक्षिणायज्ञः पुरहेतु सोमाः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो यन्त्वकरम् इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतां शरद उग्रम् महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्तात् उद्धर्षयमकवन्नायोधान्युत्सतवना मामकानां मनांसि उद्धृतरहन्वाजिनां वाजिनां निदधानां जयतायन्तु घोषः अस्माकमिन्द्रः समृद्धेषु ध्वजेष्वस्माकय्यायशवस्ताजयन्तु अस्माकं वीरा उत्तरे भवन्तस्माकं देवा अवताहवेषु अमीशान्तित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेः अभिप्रेहिन्द्रदहरत्सुकैरन्धेनामित्रास्तमसागन्धा प्रेतादयोक्ता नर इन्द्रो अशरम यच्छतु उग्रावः सन्तु बाहवो नादृश्या यथा सौथा असौ यासेनामृतः परेषामभ्येति न ओजसा स्पर्धमाना ताङ्गूहततमसापौ प्रतिरयथामीशा अन्यो अन्यन्न जानात् अन्धा अमित्रा भवता शीर्षाणा अहद इवा तेषां वो अग्निदग्धानामग्निमूढानामिन्द्रो हन्तु वरं वरम् मुञ्चामित्वा हविषाजीवनायकमज्ञातयक्ष्मादुतरायक्ष्माद् ग्राहिर्जग्राहयति वैतदे नन्दस्या इन्द्राग्निप्रमुक्तमेनाम् यदि क्षितायुर्यदि वा परेतो यदि मृत्योरन्तिगनीत एव तमाहोरामिनिर्रूतेरुपस्फारस्पारशमेनौषधशारदाया सहस्राक्षेण शतशारदेन शतायुष हविषाहारशमेनम् शतयतेमो शरदो न याति रो विश्वस्य दुरितस्य पारम् शतञ्जीव शरदो वर्धमानः शतो हेमन्तान् शतमो वसन्तान् शतमिन्द्राग्नि सविता बृहस्पतिः शतायुषा हविषेमं पुनरदुः आहार्षन्त्वा वेधन्ता पुनरागाः पुनर्नवा सर्वाङ्गसर्वान् ते चक्षुः सर्वमायुष्यते विदाम्
यमूषु वाजिनान् देवजोतौ सहावा नन्दरुतारौ रथानाम् अरिष्टनेमिमृतनाजमाशो सस्तयेतारक्षमिहाहुवेमा इन्द्रस्येव रातिमादो हुवाना स्वस्तयेनावमिवारुहेमा उर्वीन पृथिवी बहुले गभीरे मा वामेतौ मा परेतौ ऋषामा सद्यश्चिद्यश्चवसा पञ्चकृष्टि सूर्य इव ज्योतिषापस्तदाना सहस्रदाशतसा अस्य रोहिर्नस्मा परन्देवतिर्न शर्याम् महित्रीणामोऽस्तुद्यक्षं मित्रस्यार्यम्णः दुराधर्षं वरुणस्य न हि तेषामवाचननाध्वसुवारणेषु ईशे रिपुरगशौ सः यस्मै पुत्रासो अधीते प्रदीवसे मरत्याया ज्योतिर्यच्छन्द्रसराम् रात्रि व्याख्यजायति पूर्वत्रादेव्याक्षभिः विश्वा अधिश्रियोजिता ओर्वप्रा अमर्त्या निवतो देव्योद्वताः ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषधं देव्यायति अपेदुहासते तमाः सा नो अद्यस्या वयन्नितेजामन्न विक्ष्महे वृक्षेण वसतिं वजाः निग्रामासो अवीक्षत निपदबन्धो निपक्षिणाः निष्ठेनासश्चिदर्थिनाः यावयावृक्यावृकै यवयस्ते नमोर्मे अथा न सुतरा भवा उपमापेऽपि षत्तमः कृष्णं व्यक्तमस्थिता उषरुणेव यातया उपते गा इवाकरं वृणीषदोहितरदिवः रात्रिस्तोमन्न जिज्ञुषे आरात्रिपार्थिवौरजः पितरः प्रायुधामभिः दिवसदांसि बृहति वितिष्ठता त्वेषं वर्धते तमाः ये ते रात्रि नृदक्षसो युक्तासो नवतिर्नवा अशीतिस्सन्नष्टा उतो ते सप्तसप्ततिः रात्रिं प्रपद्ये जननी सर्वभूतनिवेशनीं भद्रां भगवतीं कृष्णा विश्वस्य निशाम् संवेशनीं संयमनीं ग्रहनक्षत्रमालिनीं प्रपन्नोऽहं शिवावरात्रिं भद्रे पारमशीमहि भद्रे पारमशीमह्यो नमः स्तोष्यामि प्रेतो देवी शरण्यां भौरुजप्रियां सहस्रसंहितां दुर्गा जातवेदसे सुनवाम सोमम् शान्त्यर्थं दद्विजातीनां ऋषिभिः सोमवाश्रिताः ऋग्वेदे त्वसमत्पन्नाराति यतो निदहाति वेदाः ये त्वा देवी प्रपद्यन्ति ब्राह्मणा हव्यवाहनीम् अविद्या बहुविद्या वासनः पर्षदति दुर्गाणि विश्वा ये अग्निवर्णां शुभां सौम्या कीर्तयिष्यन्ति ये द्विजाः शान्तारयति दुर्गाणि तावेव सिन्धुं दुरितात्यग्निः दुर्गेषु शमे घोरे सङ्ग्रामे रिपुसङ्कटे
अग्निचोरनिपातेषु दुष्टग्रहनिवारण्यो नमः दुर्गे शोषमेषु त्वौ सङ्ग्रामेषु वनेषु च मोहयित्वा प्रपद्यन्ते तेषां मे अभयं गुरु तेषां मे अभयं गुरवो नमः केशनी सर्वभूतानां पञ्चमी च नाम च सामा समादिशां देवी सर्वतः परिरक्षतु सर्वतः परिरक्षत्वो नमः तामग्निवर्णां तपसां नरन्ति वै रोचनी कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः सुतरसितरसे नमः दुर्गा दुर्गेषु स्थानेष्वन्नो देवी रविष्टये यैवं दुर्गा स्वं पुण्यं रात्रौ सदा पठेद रात्रिः कुशिकसो भरो रात्रिर्वा भारद्वाजी रात्रिस्तवं गायत्रम् रात्रि सूक्तं जपे नित्यं तत्कालमुपपद्यते उलोकयातुं शुशुलोकयातुं जहिष्वयातुमुदकोकयातुं सुपर्णयातुमुदगुरुतरयातुं दुषदे वप्रमृणरक्ष इन्द्रा विषङ्गवृट्टिपं ऋणं पिशाचिमिन्द्रसमृणा सर्वौ रक्षो निबर्हया रक्षाणो अग्ने तव रक्ष वीरा रक्षाण सोमकप्रेणानः प्रतिस्फुरविरोजवीर्णवोः दहि रक्षो महीचिद्वावृधानम् ब्रह्म च ते जातवेदो नमश्चेयञ्जहि सदमितवर्धनी भूत रक्षाणो अग्ने तनो जानतो कारक्षोतरसन्वो अपरायच्छन्न गणानां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमां ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोदिभिस्सीदसादनां जातवेदसे सुनवाम सोममराजि यतो निदहाति वेदाः स नः पर्षरति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः क्षेत्रस्य पतिना वयं हितेनेव जयामसि कामश्वं पोषयित्वासनो मृळातीदृशे वास्तोष्पदे प्रतीजानि ह्यस्मान् स्वावेषु अनमीवो भवानः यत्त्वेमहे प्रतितन्नो जुषस्वशन्नो भवद्विपदे सञ्जदुष्पदे वास्तोष्पदे पतरणो न एदिकयस्पानो गोभिरश्वे विरिन्दो अजरासस्ते सख्ये स्यामपि देव पुत्रान् मृतीनो दुषस्वा वास्तोष्पदे षण्मया सौसदा दे दक्षीमहिरण्वया गातुमत्या पाहि क्षेम उत योगे वरन्नो यूयं वात स्वस्तिभिः सदा नः अमी बहावास्तोष्पदे विश्वारूपाण्या विशन्न सखा सुषेव एति नः स्वप्नाधिकरणे सर्वन्निष्वापयाजिनम् आसूर्यमन्यान् स्वापयत्यूरञ्जाग्रहाजम् अजगरो नाम सर्पः महान् तस्मिन् हि सर्पस्सुधीतस्ते नत्वा स्वापयामसि सर्पः सर्पो अजगर सर्पिरविशो महान् तस्य सर्पा सिन्धवस्तस्य गाढमशीमहि
कालिको नाम सर्पो नवनागसहस्रबलः यमनहृदेहसो जातो यो नारायणवाहनः यदि कालिकदूतस्य यदि काः कालिकाद्भयात् जन्मभूमिमतिक्रान्तो निर्विशो याति कालिकः आयाहीन्द्रपतिभिर्यज्ञमिमन्नो भागधेयञ्जुषस्वा तृप्ताञ्जहुरमातोळस्येवयोषा भागस्ते पैतुष्वसे पपामि वा यशस्करं बलवन्दं प्रभुत्वन्तमेव राजाधिपतिर्बभूव सङ्कीर्णनागाश्वपतिरन्नराणा सुमङ्गल्यौ सततं दीर्घमायुः कर्कोटको नाम सर्पो यो दृष्टिविष उच्यते तस्य सर्पस्य सर्वत्वं तस्मै सर्प नमोऽस्तु ते मा बिभेर्नमर्ष्यति परित्वापामि सर्वदा घनेन हन्विवृष्टिकमहं दण्डेनागतम् आदित्यर्थवेगेन विष्णुबाहुलेन च गरुडपक्षनिपातेन भूमिं गच्छ महायशाः गरुडस्य जातमात्रेण त्रयो लोकाः प्रकम्पिताः प्रकम्पिता मही सर्वा सशैलवनकानना गगनन्नष्टचन्द्रार्कञ्ज्योतिषन्न प्रकाशते रुद्रावयपीताश्च मारुतो न प्रवायति मारुतो न प्रवायत्योन्नमाः भो सर्पभद्रभद्रन्ये दूरं गच्छ महायशाः जन्मेतस्य यज्ञान्ते आस्तिकवचनौ स्मरा आस्तिकवचनौ श्रुत्वा यः सर्पोर्निवर्तते शतदा विद्यते मूर्तिशुंशवृक्षफलं यथा अगस्त्यो माधवश्चैव मुचुकुन्दो महामूलिः कपिलो मुनिरास्तिकः पञ्चेते सुखशायिनः नर्मदायै नमः प्रातर्नर्मदायै नमो निशि नमोऽस्तु नर्मदे तुभ्यं त्रायिमा विषसर्पदः यो जरत्कारुणाजातोदरत्कन्यां महायशाः तस्य सर्पोऽपि भद्रन्ते दूरं गच्छ महायशाः आकृष्णेन रजसा वर्तमानोऽन्वेषयन् नमृतं मर्त्यञ्जा हिरण्येन सवितार्थेना देवो याति भुवनानि पश्यन् आप्यायस्व समेतते विश्वदस्सोमो वृष्ण्यां भवावादस्य सङ्गथे अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अयम् अपावृतां सुजिन्वति उद्बुद्यद्भव समानसस्कायः समग्निमिन्द्रं बहवः सनीराः दधिग्रामग्निमुषितं च देवी मिन्द्रावतो वसेनिं भजेवः बृहस्पते अतियदर्यो अर्हा जुमद्विभाति क्रतुमज्जनेषु यद्दीरयच्छव सरुदप्रजात तदस्मा शुद्रवीणन्धे चितराम् शुक्रशु शुक्वा उशोन्जारः पप्रासमीचि दिवो न ज्योतिः शमग्निरग्निभिः करच्छन्नस्तपतु सूर्याः संवादो वात्तरपा अपसृताः कजानश्चित्रा भूवदूति सदा वृधः सखा कयाशतिष्ठया वृता केतुं कृण्वन्न केतवेपेशो मर्या अपेशते
समुषद्वीर्जायदाः तच्छयोरारूणी महे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जीगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे ॐ नमो ब्रह्मणे नमो अस्तग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि नो नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि शान्ता पृथिवी शिवमन्तरिक्षन्त्योर्नो देव्यभयन्नो असो शिवादिशा प्रतिशा उद्दिशो न आपो विद्युतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः। हरि ओम अहं रुद्रेभिर्वसु विश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणो भाभिभरम्यहमिन्द्राग्नि अहमश्विनो भा अहं सोममाहनसं बिभरम्यहं द्रष्टारमुतभूषणं भगम् अहं दधामिद्रवीण हविष्मते सुप्राव्ये यजमानाय सुन्वते अहोराष्ट्री संगमनी वसूना चिकीर्षे प्रथमाय तामा देवा यदुः पुरुत्रा भूरिस्थात्राम्बूर्या वेशयन्ति मया सो अन्नमत्तियो विपश्यति यः प्राणीति यहीं शृणोत्युक्तम् अमन्तवो मान्त उपक्ष्यन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि अहमेव स्वयमिदं वदामि दुष्टं देवेभिरुतमानुषेभिः यं कामये तन्तमुग्रं गृह्णोमितं ब्रह्मानन्दमृषिन्दौ सुमेधाम् अहौ रुद्राय धनुरातनोमि ब्रह्मद्विशेषरवे अन्तवाउ अहञ्जनाय समदं गृह्णोम्यहन्त्यावा पृथिवी अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वा तत्समुद्रे ततो विदिष्ठे भुवनान् विश्वोत्तामून्यां वर्ष्मणोपस्पृशामि अहमेव वातो इव प्रवाम्यारभमाणा भुवनानि विश्वा परोति वा पर एना पृथिव्यै दावति महिना सम्बभूवा बृहस्पते प्रथमं वाचो अग्रैन्यत्रैरोतनामधेयन्दधानाः यदेषां श्रेष्ठं यदरिप्रमासीत् प्रेणादेशान्निहितं गुहाभिः सप्तूमिवतित उना पुनन्दो यत्र धीरा मनसा वाचमक्रता अत्रासखाय सख्यानि जानते भद्रेशान् लक्ष्मीर्निहिताधिवाची यज्ञेन वाचः पदवीयमायं दामनवविन्दन् ऋषिषु प्रविष्टा तामाभृत्याव्यददुः पुरुत्राताौ सप्तरेभा अभिसन्नः वन्दे
उदतवः पश्यन्न ददर्शवाचमुदतवः शृण्वन्न शृणोत्येनाम् उदोत्तस्मै तन्वा ससरे जाये भवत्य उशति सुवासाः उदत्वौ सख्ये स्थिरपि तमाहुर्नैनौ हिनवन्त्यपि वाजिनेषु अधेरिन्वाचरति मायैष वाजौ शुश्रुवाौ अफलामपुष्पाम् यस्तित्याज सतिविदौ सखायन्न तस्य वाच्य विभागो यदि शृणोत्यलोकौ शृणोति न हि प्रवेद सुकृतस्य बन्धाम् अक्षणबन्धः कर्णबन्धः सखा यो मनोजवे श्वसमा बभूवुः आदघना स उपकक्षा स उत्वे हृदा इव स्नात्वा उत्वे ददुश्रे हृदा दष्टेषु मनसो जवेषु यद्ब्राह्मणा संयजन्ते सखायः अत्राहत्वं विजहुर्वेद्याभिरोह ब्रह्माणो विचरन्त्युत्वे इमे ये नारवाङ्गपरश्चरन्ति न ब्राह्मणासो न सुते कौरासः त एते वाचमभिवद्य पापया श्रीश्चन्द्रन् तन्वते अप्रजज्ञयः सर्वे नन्दन्ति यशसा गोतेन सभासाहेन सख्या सखायः किल्बिषस्पृथ्वीतुषणिरिहे शामरौ हितो भवति वादीनाय ऋचाद्वः पोषमास्ते पुष्पा गायत्रन्तो गायति शक्वरीषु ब्रह्मात्वो वदति जातविद्या यज्ञस्य मात्रा मिमीमीनवः द्रवसमरूणच्युतं दिवो दासंवतरेष्वाय दाशुषे या शशवन्दमाजखादा वसंवणिन्दाते रात्राणि तविषा सरस्वती इयं शुष्मे भिर्विसखा इवारुजत्सानो गिरीणा कविषेभिरूर्मिभिः पारावतग्निमवसे सुरुक्तिभिः सरस्वती मा विवासे मदीतिभिः सरस्वती देवनिधो निबर्हय प्रजा विश्वस्य पुरुषयस्य मायिनाः उदक्षिरेभ्यो वनीरविन्दो विषमेभ्यो अस्रवो वाजिनीवति प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतो यस्वा देवी सरस्वत्युपब्रूते धने हिते इन्द्रन्नवृत्रदूर्ये वन्दे विसरस्वत्यवाजेषु वाजिनी हृदा भूषे वनस्तनीम् उदस्यानः सरस्वती घोरा हिरण्यवर्तनिः वृत्रग्निवष्टसुष्टुतिम् यस्या अनन्दो अहरुतस्ते षष्ठरिष्णुरण्णवः अमश्चरतिरोरुवत सा नो विश्वातिद्विषस्वसुरोरन्यारुतावरी अतन्नहे वसूर्याः उत नः प्रिया प्रियासु सप्तस्वसा सुजुष्टा सरस्वती स्तोम्या भूद आपप्रशी पार्थिवान्निर्व्रजो अन्तरिक्षम् सरस्वती निरस्मादो त्रिशतस्था सप्तधा पञ्चदा वर्धयन्ति वाजे वाजे हव्या भूद पयामोहिम्ना महिना सुजे गीते
युम्नेभिरन्या अपसामवस्तमा रथ इव बृहती विभ्वने कृतोपस्तुत्यादिकीदृशा सरस्वती सरस्वत्यभिनो ने शिवस्योमावस्परि पयसा मान आधोग दुषस्वन सख्या वेश्या क्षमातक्षेत्राण्यरणानिगर्मा ॐ विष्णोर्नकं वीर्याणि प्रवोचय्यः पार्थिवानि विममेरजांसि यो अस्कभायरुत्तरौषधस्थं विचक्रमाणस्त्रेधोरुगायः प्रदद विष्णुस्तवते वीर्येण मृगो न भीमः कूचरोगीरिष्ठाः यस्योरुषदृशविक्रमणे स्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णवेशूषमे तुमनमगिरीक्षित उरुगायाय वृष्णे य इदं दीर्घमयदंसरस्थमेको विममे त्रिभिरुत्पदेभिः यस्य त्रिपूर्णामधूनापदा न्यक्षीजमाना स्वधया मदन्ति य उत्तधातो पृथिवी मुदद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमभिपाथो अस्यान्नरो इतरा देवयवो मदन्ति उरुक्रमस्य सैबन्धुरित्था विष्णोः पदे परमे मदभौत्साः तावां वास्तु युष्मसिकमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राहतदुर्गायस्य कृष्णः परमं पदमवभाति भूरि प्रवः पान्तमन्थसोऽधियायते महेशूराय विष्णवे चार्जता यासानूनि परभवतानामदाभ्यामहस्तस्थतुरगवदेव साधुना एष मिथ्या समरणौषिमीवतोरिन्द्रा विष्णु सुतपावामुरुष्ये यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तुरसनामुरुषथाः तायीं मर्धन्ति मह्यस्य भोस्यन्निमातरा नयति रेतसे भुजे दधादिपुत्रो वरं वरं विदुर्नाम तृतीयमधिरोचने दिवः तत्तरिदस्य पौष्यं गृणीमशीनस्यत्रातुरवृतस्य मीयुषाः यः पार्थिवानि त्रिभिरुक्रविष्णोर्गायाय जीवसे द्वे इदस्य क्रमणे स्वरदृशो भिक्षाय मर्दो भुरण्यति तृतीयमस्य न गिरा दधर्षति वयश्च न पदयन्तः पदत्रिणः चतुर्भिः साकन्नवतिञ्जनामभिश्चक्रन्न वृत्तं व्यतीयरविपद बृहच्छरीरो विमिमा नरुक्वभिर्युवा कुमारः पत्येत्याहवाम् भवामितो न सेव्यो घृतासूतिर्भूतद्युम्न एव या ऊसप्रथाः अथा दे विष्णो विदुषा चिदर्ध्यस्तोमो यज्ञश्च राज्ञो हविष्मता यः पूर्व्याय वेदसे नवीयसे सुमज्जानये विष्णवे ददाशति यो जातमस्य महतो महे प्रवत्से दुष्टवो भिर्युज्यन्तिदाभ्यसत तमुस्तोतारः पूर्वे यथा विदरुदस्य गर्भं जनुषा पिपर्तना आस्य जानन्दो नाम चिद्विभक्त नमस्ते विष्णो सुमतिं भजामहे
स्तमस्य राजा वरुणस्तमश्विना क्रतुमुत चन्दमारुतस्य वेदसा दाधार दक्षमुत्तममहर्विदं व्रजञ्च विष्णुस्सखीवाव अपूर्णुते आयो विवाय सचथाय दैव्य इन्द्राय विष्णुस्सुकृते सुकृतोरः वेधा अदिनवद्रिषधस्त आर्य मृतस्य भागे यजमानमाभोजत तव श्रिये मरुतो मर्जयन्तरुद्रयत्ते गनीमचारु चित्रम् पदय्य विष्णोरुपमन्निधायितेन वासि गुह्यन्नाम गोनाम् सौवाङ्गरमणा समिषाहि नोमीन्द्रा विष्णु अपसस्वारे अस्या दृशेथाय यज्ञन्दवीणञ्च धत्तमरिष्टैर्नः पतिभिः पारयन्ता या विश्वासाञ्जनितारामतीनामिन्द्रा विष्णु कलशा सोमधाना प्रवाङ्गिरश्यस्यमाना अवन्तु प्रसोमा सो गीयमाना सो अर्कैः इन्द्रा विष्णु मदवती मदानामा सोमयी यातन्द्रवीणो दधाना संवामञ्जन्दक्तुविरं मदीना संस्तोमासशस्यमाना सौक्थैः आवामश्वासो अभिमातिशाह इन्द्रा विष्णु सधमादो वहन्दो दुषेथां विश्वाहवो नामदीनामुपब्रह्माणि शृणुतं गिरो मे इन्द्रा विष्णु तद्वनयायं वां सोमस्य मदपुरुषकरमादे अक्रूणतमन्तरिक्षं वरीयो प्रथतं जीवसे नोरजांसि इन्द्रा विष्णु हविषा वावृधाना ग्राद्वाना नमोसारातहव्या घृतासुरी प्रवीणं धत्तमस्मे समुद्रस्थः कलशः सोमधानाः इन्द्रा विष्णु पिबतं मदवो अस्य सोमस्य रसदा जठरं वृणेधाम् आवामन्धांसि मदिराण्यगमन्नुपब्रह्माणि शृणुतो हवं मे उभाजिज्ञथुर्न पराजयेथेन परा जिज्ञे कतरश्चनयनोः इन्द्रश्च विष्णो यदपस्पृधेदां त्रेधा सहस्रं वितरैरेधाम् परो मात्र यातन्वा वृथा ननते महितवमनवश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं वारमस्य वित्से न ते विष्णो जायमानो न जातो देव महिम्नः परमन्दमापा उदस्तभ्नानाकमृष्वं बृहन्दं दादरथ प्राचीं वकुवां पृथिव्याः इरावली धेनुमतिः भूतौ सूयवसिनी मनुषे रजस्या व्यस्तभ्नारोदसी विष्णवे ते दादरथ पृथिवी मभितो मयूखैः उरुयज्ञाय चक्रधुर्लोकं जनयन्ता सूर्यमुषा समग्निं दासस्य चिदृशसि परस्य माया जगन्नधुरन्नरावृतनाज्येषु इन्द्रा विष्णु द्रुभिदा शम्बरस्य नवपुरो नवतिञ्जष्णधिष्ठम् शतं वरजिनः सहस्रं च साकौ हथो अप्रत्यसूरस्य वीरान् इयं मनीषा बृहति बृहन्तो रुक्रमादवसा वर्धयन्ति
हरेवां सोमं विदथेषु विष्णोऽपि नवतमिषो वृजनेष्विन्द्रा वषट्टे विष्णवास आकृणोमि तन्मे जुषस्व शिपिविष्टहव्याम् वर्धन्तुर्वागुष्टुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः नूमरतोदयते सनिष्यन्यो विष्णव उरुगाया यदाशोत प्रयस्सद्राजा मनोसायजात एतावन्तन्नर्यमाविवासात् त्वं विष्णो सुमतिं विश्वजन्यामपराजितामेव यावो मतिन्दाः परजो यथा न सुविदस्य भूरेरश्वावतः पुरुश्चन्द्रस्य रायः त्रिर्देवः पृथिवीमेष एतां विचक्रमेष तरसा संहित्वा प्रविष्णुरस्तु तव सस्तवीयान्वेषौ स्थवीरस्य नाम विचक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषेदशस्यन्न ध्रुवासो अस्य कीरयोदना स उरुक्षित्यं सुजनीमाचकार प्रदत्ते अद्य चेऽपिविष्टनामा यशौ सामि वयुनानि विद्वान् तन्त्वा गृणामि तव समतौ व्यान् क्षयन्तमस्य रजसः परागे किमित्ते विष्णो पर्यक्षं भूत्वयद्वक्ष्येषि विष्टो अस्मि मावरपो अस्मदपगूह एतद्यदन्यरूपस्समिते बभूथा वषट्ते विष्णवास आकृणोमि तन्मे जुषस्व शिविष्टहव्याम् वरधन्तुत्वा सुष्टुतयो गिरो मे यूयं पाद स्वस्तिभिः सदा नः रुद्राय प्रचेतसे मीरुष्टोमायतव्योऽसे वोचे वसन्तमौहृदे यथा नो अदितेः करत्पश्वे नृभ्यो यथा गवे यथा तोकाय रुद्रियम् यथा नो मित्रो वरुणो यथा रुद्रष्टिके ददे यथा विश्वे सजोषसः गाथपतिं मेधपतिं रुद्रञ्जला शभेषजाम् तच्छय्यो सुम्नमीमहे यः शुक्र इव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानां वसूः शन्नः करत्यर्वते सुगम्येशाय मेष्ये नृभ्यो नारिभ्यो गवे अस्मे सोमश्रियमधिनिदे इषदस्य नृणाम् महिषवस्तु विनृम्णाम् मानः सोमपरिवादो मारातयो जुहुरन्दा आन इन्दो वाजे भजा यास्ते प्रजा अमृतस्य परस्मिन् धामनृतस्य मूर्धानाभासोमवेद आभूषन्ति सोमवेदः इमा रुद्राय तवसे कपरदिने क्षयवीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं मृष्टङ्ग्रामे अस्मिन् नातुराम् मृडानो रुद्रोत्तनो मयस्मृति क्षयद्वीराय नमसा विधेमते यच्छन्दयोष्टमनूराये जे पिता तरश्या मदव रुद्रप्रणीदिषु
अश्याम ते सुमतिन्देवयज्जया क्षयवीरस्य तव रुद्रमेढभः सुम्नायन्निन्द्विषो अस्माकमाचरारिष्टवीराजोवामते हविः त्वेषं वयं रुद्रं यज्ञसाधौ वङ्कुं कविमवसेनुं भयामहे आरे अस्मद्दैव्यो हेरो अस्य तु सुमतिमिद्वयमस्यावृणीमहे दिवो वराहमरुशङ्कपरदिन त्वेषौ रूपं नमोऽसानिं भयामहे हस्ते बिभ्रद्भेषजावार्या निशर्मवरमच्छरदिरसमभ्यय्यौ सत इदं पितरे मरुदामुच्यते वजस्वादो स्वादीयो रुद्राय वर्धनम् रास्वाचनो अमृतमृतभोजनन्त्वने तोकायतनोऽन्यायमृळा मानो महान्तमुतमानो अर्भगमानो क्षन्दमुतमानो उक्षितम् मानो वदे पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीर्षः मानस्तो केतन ये मानो आयो मानो गोषु मानो अश्वेश्वरीर्षः वीरान्मानो रुद्रभावितो बोधिरविष्मन्दस्सरवित्वा हवामहे उपदे स्तोमान् पशुपा इवाकरौ रास्वा पितरमरुताौ सुम्नमस्मे भद्राय ते सुमतिर्मृळयत्तमाथा वयमवैते वृणीमहे आरेते गोग्नमुतभू शग्नं क्षयद्वीरसुम्नमस्मेते अस्तु मृळा च नो अधि च ब्रू देवाधाजनः शर्मो यच्छद्विपरः अवोचाम नमो अस्मा अवस्य वशृणोतु नो हवो रुद्रो मरुत्वान् तन्नो मित्रो वरुणो मामहन्तामदीतिः सिन्धुः पृथिवी उदद्यौः आते पितरमरुता सुम्नमे तु मानः सूर्यस्य सन्दृशो योथाः अभिनो वीरो अर्वदिक्षमे प्रजाये महिरुद्र प्रजाभिः त्वारत्तेभिरुद्रशन्त मे विश्वतो हिमा अशीयभेषजेभिः व्यास्मद्वेषो वितरव्यवो यमीवाश्चातयस्वाविशोचिः श्रेष्ठो जातस्य रुद्रश्रियासि तव स्तवस्तवसा वज्रबाहो परशीणः पारमौहसस्वस्ति विश्वा अभीतिरपसो योधि मात्वा रुद्रचक्रुधा मानमो भिर्मारुष्टोति वृषभवासहोति पुन्नो वीरा अर्पय भेषजेभिरभिषक्तमन्दाभिषदा शृणोमि हवीमभिरहवतेजो हविरभिरवस्तो मे भीरुद्रन्दीशीया ऋतोदरस्वहवो मानो अस्यै बभुरुस्सुशिप्रो रीरधन्मनायै उन्मामवन्दवृषभो मरुत्वा त्वक्षीयसा वयसा नाधमानम् घृणीवच्छायामरपा अशीया विवासेयौ रुद्रस्य सुम्नाम् क्वास्यते रुद्रमृळया कुर्हस्तो यो अस्ति भेषजो दलाशः अपभर्तारपसो दैव्यस्याभीर्मा वृषभदक्षमीधाः
प्रबभ्रवे वृषभाय ते वहोमहि सुष्टुतिमीर्यामि नमस्याकल्पलीगिनन्दमो भिर्गृणीमसिद्वेषं रुद्रस्य नामा स्थिरेभिरङ्गैः पुरुरो उगुरो बभुरुशुकरेभिः पिपिषेरण्यैः ईशानादस्य भुवनस्य भूरे नवा ऊयो शतरुतरागसूर्यम् अर्हन् बिभर्षिताय कानि धन्वार्हन् निष्कैयजतं विश्वरूपम् अर्हन् निजन्दयसे विश्वमभन्नवा ओजी यो रुद्रत्वदस्ति स्तुहि श्रुतङ्गरतसदैवा न मृगन्न भीममुपहत्वमुग्राम् मृडाजरित्रे रुद्रस्तवा नोन्यन्ते अस्मिन्निवापन्तु सेनाः कुमारश्चित्पितरं मन्दमानं प्रतीनानामरुद्रोपयन्ताम् भूरेर्दातारौ सत्त्वगृणीशे सुतस्त्वम्भे शजारास्यस्मे यावो भेषजामरुदश्रुति नियाशन्तो मावृषणो यामयो भो यानि मनुरवरूणि तापितानस्ता सञ्जयो रुद्रस्य वश्मि परिणो हेति रुद्रस्य वृज्याः परित्वेषस्य दुर्मधुरमही गाद अवस्थिरामगवद्भ्यस्तनुष्वमीन्वस्तोकायतनो यायमृळा एवा बभरो वृषभजे गिरान यथा देवनरूणीशेनहंसि अवनशृण्वो रुद्रे हवो दिबृहदवो देम विदधे सुवीरा इमा रुद्राय स्थिरदन्वने गिराः क्षिप्रेशो वे देवाय स्वधावने अषाढाय समानाय वेदसे तिग्मायुधाय भरता शृणोतु नः सहिक्षयेण क्षम्यस्य जन्मो नः साम्राज्येन दिव्यस्य चेतोति अवन्नवन्दीरुपनो दुरश्चरानमीवो रुद्रजासो नो भवा याते दिद्युदवो दृष्टादिवस्परिक्ष्मयातरते परिसारोणक्तु नः सहस्रन्दे स्वपिवातभेषजामानस्तोकेषु तनोयेषु ऋषः मानोऽधि रुद्रमापराधामाते भूमप्रसीदौ हीडस्या आनो भजबलिषीजीवशंसे यूयम्बा तस्वस्तिभिः सदा नः आवो राजानमध्वरस्य रुद्रौ होतारौ सत्येजौ रोदस्योः अग्निम्बुरातो नयित्नो रजित्ता हिरण्यरूपमवसे कृणध्वाम् तमुष्टुहि यस्य शुस्सुधनवायो विश्वस्य क्षयोति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमो भिर्देवमसूरन्द्वस्य भुवनस्य पितराङ्गीर्विराभि रुद्रन्दिवा वर्धया रुद्रमक्तौ बृहन्दमृष्वमजरौ सुषुम्नमृतघुवेम कविने शिदासाः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उरुदारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् मातो न इन्द्रक्षुमन्दं चित्रङ्ग्राभौ संरूपाय महाहस्ती दक्षिणेन विदमाहित्वा तु विगूर्तु विदेष्णन्तु विमात्रमवोभिः नहित्वा शूरदेवानमरता सोदित्सन्दम्
धीमन्दगां वारयन्ते एतोन्विन्द्रौस्तवामेषा नं वस्वस्वरागम् नराधो सावर्दिषन्नः प्रस्तोषजुभोगा दक्षवत्सावगीयमानम् अभिराधो साजुगुरट आनो भरदक्षिणेनाविसव्येन प्रमृषा इन्द्रमानो वसोर्निर्भाक उपक्रमस्वाभरदुषदा दृष्णो जनानाम् अजाशुष्टरस्य वेदाः इन्द्रय उनुते अस्तिवाजो विप्रे भिस्सनित्वः अस्माभिस्सदोषनुहि सद्यो जुवस्ते वाजा अस्मभ्यो विश्वश्चन्द्राः वशयेश्चमक्षु जरन्ते ॐ सूर्यो नो दिवसपादुवादो अन्तरिक्षात् अग्निर्नः पार्थिवेभ्यः जोषा सवितर्यस्य देहरश्च समाम् अर्हति पाहिनो दिद्युतः पदं द्याः चक्षुरन्नो देवस्य विदा चक्षुरन्न उत परवदः चक्षुर्धाता दधातुनः चक्षुरन्नो देहि चक्षुषे चक्षुर्विख्यैतनोभ्याः सञ्चेदं विजापश्येम सुसन्दृशन्दा वयं प्रदीपश्येम सूर्या विपश्येम नृचक्षुषः पृथिवी शिवमन्तरिक्षन्द्योर्नो देव्यभयन्नो अस्तु शिवादिश प्रतिश उद्दिशो नापो विद्युतः परिपां सर्वदः शान्तिः